मंत्रस्य शिवऋषि अनुष्टुप छंदः श्रीमा सरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे पाठे विनियोगः। ओम नमः चंडिकायै। मार्कंडेय उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मंत्राणाम विकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारस समाप्तेन च पुण्यस्य तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदायैनं नित्यं जपति सस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नर न चैवाप्यतस्तस्य भयं क्वापि हजायते नापमृत्युव संयाति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्न मिदं प्राप्यते बुधये सौभाग्यादि च यत्किञ्चित् दृश्यन्ते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवत्येव समग्रापि तथा प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्य सम्पदा शत्रुहानि परो मोक्ष स्तूयते सा न किं जनै। ओम श्री जगदम्बार्पणमस्तु। चिंतित मनोरथ सिद्धिरस्तु। संकल्प सिद्धिरस्तु।